कृष्णा तुमको भी थोड़ा सा माखन देगा, लोगे? ये नटखट माखन चला रहा था, मैंने इसे मना किया और इससे माखन वापस ले ला। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव। तस्मात् नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं निकटं हत्वा सुखिनस्याम माधव।